બોલીએ ગણપતિ ગજાનંદ મહારાજ કી જય। આજનું બહુ જ મસ્ત શ્રી સંકટનાશન ગણેશ સ્ત્રોતમ તમારી સમક્ષ લઈને આવી છું। બહુ જ પાવરફુલ સ્ત્રોત છે, તો તમે જરૂરથી પૂરો સાંભળજો અને દરરોજ સવાર સાંજ કરશો તો તમારી લાઈફમાં બહુ જ ફેર લાગશે તમને। તો ચાલો આપણે ચાલુ કરીએ। ગણપતિ ગજાનંદ મહારાજ કી જય। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्या, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिम्। जपे गणपति स्तोत्रं षड्भिर्मासहि फलं लभेत्, संवत्सरेण सिद्धिं च लभते नात्र संशय। अष्टाभ्यो ब्राह्मणेभ्यः लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री संकटनाशन गणेश स्तोत्रम संपूर्णम्।